शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपोमृतपत् सोमः पुरुचित्पुरुषत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ
सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ
सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुजित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ
सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ
सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ सोमपो मृतपत् सोमः पुरुचित् पुरुसत्तमः विनयो जय सत्यसन्धो दाशार्ह सत्त्वतां पतिः। ॐ नमः इति।